ശാന്തം ശംഭുതനുജം ശാന്തം ശംഭുതനുജം സത്യമനാധാരം ജഗദാധാരം ജാതൃാനോകുണാതീതം ഗുരുണാതീതം വല്ലീവത്സലഭൃംഗ്യകുണ്യം വരകുണ്യം तेन सारमुदारं प्रणमद दिवेशं गुहमावेशम् विष्णुब्रह्मसमर्थ्यं भक्तजनादित्यं वरुणादित्यं भावाभावजगत्रयरूपमथारूपं दिदसारूपम् नानाभुवनसमाधेयं विनुधाधेयं, वरराधेयं हेयूराङ्गनिषङ्गं प्रणमददेवेशं गुहमावेशं स्कन्दं कुङ्कुमवर्णं स्कन्दमुदानृन्दं परमानन्दम् ज्योतिस्तोमनिरन्धरम्यमहस्साम्यं मनसायाम्यं मायाशृङ्खलबन्धविहीनमनादीनं परमादीनं शोकापेदमृदान्दं प्रणमददेवेशं गुहमावेशं व्यालव्यावृतभूषं हस्वसमालेवं भवनालेपं मनाकाय व्ययमाकायं भक्तत्राणनशक्त्यायुक्तमनुुक्तं प्रणयासक्तं सुब्रह्मण्य यं प्रणमद देवेशं गुहमावेशम् श्रीमत्सुन्दरकायं हिष्टजना सुजनासेव्यं सुजडा सेव्यं सेवा तुष्टसमर्पितसूत्रमहासाद्रं पववीदाहं नानायोनिमयोनि प्रणमदेवेशं गुहमावेशं मान्यं मञ्जुजडा सर्पं जितकन्दर्पम् आकल्पामृतरलतरङ्गमनासङ्गं सकलासङ्गम् साह्यदितरभास्वन्दं हवितस्वान्दं दिदफ्री स्वान्दं कामं कामं कामिनिकामं देवेशं गुहमावेशं शिष्टं शिवजनतुष्टं बुधहृदयाकृष्टं हृदपापिष्टं नादादन् दद्युदिमेकमनेकमनासङ्गं सकलासङ्गं दानविनर्दिदनिर्जरदारुमहावीरं तिमिरावीरं कालाकालमकालं प्रणमददेवेशं गुहमावेशं नित्यं नियमहृदिस्थं सत्यमनागारं भुवनागारं बिन्दुकारणलितशरीरमुरोहारं महिमाहारं कौमारीकरपीडितपात्रपयो जातं दिविभूजातं खण्डे कालमकालं प्रणमदेवशं गुहमावेशम् देवेशं गुहमावेशं देवेशं गुहमावेशम्